नमो नमो विद्वांसः। विगते पाठे अस्माभिः भूधातोः लृङि लकारे रूपाणि साधितानि। इदानीम् एतद् वक्तव्यं यत् धातुभिः सह अर्थात् तिङन्तपदैः सह उपसर्गाणां यः प्रयोगो भवति तदर्थभेदनिरूपणाय यथा भूधातुः सत्तार्थकः अस्ति, तेन सह यदि उपसर्गस्य अनोः प्रयोगः भवति तर्हि स एव धातुः अनुपूर्वकः भूधातुः अनुभवार्थको भवति। सम् इत्युपसर्गे प्रयोज्यमाने सति स धातुः संभवार्थको भवति। प्र इत्युपसर्गे प्रयोज्यमाने प्रभवार्थको भवति। एवं तत्तत् उपसर्ग वसात् एकस्यैव भूधातोः ते भिन्नाः भिन्नाः अर्थाः जायन्ते। अतएव कारिकया उक्तमपि उपसर्गेण धात्वर्थो बलादन्यत्र नीयते प्रहाराहार संहार विहार परिहारवत्। तत्र इदं विचारणीयं यत् यथा वेदे उपसर्गाणां प्रयोगः धातोः पूर्वः अपि भवति, धातोः परः अपि भवति, स च व्यवहितोऽपि भवति अव्यवहितोऽपि भवति। सूत्रितम् अपि सूत्रकारेण छन्दसि परेऽपि। अनेन सूत्रेण वेदे उपसर्गाणां धातोः परः अपि प्रयोगः भवति इति बोध्यते। एवं व्यवहिताश्च इति सूत्रेण स्वप्रयोगः पूर्वो वा स्यात् परो वा स्यात् उभयत्रापि व्यवहितोऽपि भवति अव्यवहितोऽपि भवति किञ्च व्यवहितोऽपि भवति। यथा पश्यन्ति भवन्तः तेषु तेषु मन्त्रेषु आनो भद्राः क्रतवो जन्तु विश्वतः। अत्र आ शब्दः मन्त्रस्य आदौ प्रयुक्तः, मध्ये जन्तु इति क्रियापदेन सह तस्य सम्बन्धः वर्तते, किन्तु तत्र मध्ये अनेकेषां पदानां व्यवधानम् अस्ति। नः भद्राः क्रतवः इत्येतेषाम्। आकृष्णेन रजसा वर्तमानो निवेशयन् अमृतं मर्त्यञ्च हिरण्ययेन सविता रथेन देवो जाति। जाति इति तिङन्तेन पदेन सह आङ् इत्यस्य उपसर्गस्य सम्बन्धः अस्ति। तत्र मध्ये बहूनां पदानां व्यवधानम् अस्ति। किं लोकेपि तथैव प्रयोगो भवति? तिङन्तेन पदेन सह उपसर्गस्य प्रयोगः पूर्वोऽपि भवति परोऽपि भवति व्यवहितोऽपि भवति अव्यवहितोऽपि भवति। तत्र उच्यते नहीं, लोके व्यवस्था वर्तते यत् उपसर्गाणां प्रयोगः धातोः पूर्व एव भवति, स च अव्यवहित एव भवति, न परो भवति नापि व्यवहितो भवति। तदर्थं
व्यवस्थां वदति भगवान् सूत्रकारः ते प्राग्धातोः इति सूत्रेण। सूत्रेऽस्मिन् ते इति तद् शब्दस्य प्रथमा बहुवचने रूपं वर्तते। प्राक् इति प्रथमान्तं, धातोः इति पंचम्येकवचनान्तं। ते इति पदेन पूर्वोक्ताः उपसर्गसंज्ञकाः गतिसंज्ञकाश्च शब्दाः परामृश्यन्ते। पूर्वम् उपसर्गसंज्ञा विहिता उपसर्गा क्रिया योगे, गतिसंज्ञापि विहिता गतिश्च इत्याभ्यां सूत्राभ्यां। ते उपसर्गसंज्ञकाः गतिसंज्ञकाश्च ये प्रादयः शब्दाः सन्ति। तेषां प्रयोगः कुत्र भवति? उच्यते धातोः प्राक्। धातोः इति पंचमी निर्देशात् अव्यवहितः अपि अर्थः लभ्यते परिभाषया। धातोः अव्यवहितः प्राक् भवति, पूर्वतया प्रयोक्तव्यः उपसर्गः, न तु परतया नापि व्यवहिततया। ते प्राक् धातुः इति सूत्रेण व्यवस्था कृता। ते गत्युपसर्गसंज्ञकाः धातोः प्रागेव प्रयोक्तव्याः। प्रागेव इति नियमितम्, प्रागेव न तु परतया। व्यवस्थायाम् अस्यां कृतायां सति उपसर्ग योगे भू धातौ यानी कार्याणि विधातव्यानि णत्वादीनि तानि इदानीम् उच्यन्ते। आनि लोट इति सूत्रेण णत्वं विधीयते। कस्य? लोटि लकारे आनि उत्तम पुरुषैकवचने मेः न्यादेशे कृते तस्य आडुत्तमस्य पिच्च इति आडागमे कृते यद् रूपं जायते आनि, तस्य आनि इत्यस्य यः नकारः तस्य नकारस्य णत्वं विधीयते आनि लोट इति सूत्रेण। यतो हि सूत्रस्य अस्य अर्थः अस्ति उपसर्गस्थात् निमित्तात् परस्य लोडादेशस्य आनि इत्यस्य नस्य अणः स्यात्। कथम अयम् अर्थः? द्विपदस्य सूत्रस्य संजातः द्वे एव पदे वर्तेते। अत्र आनि इति एकं, लोट इति द्वितीयम्। उभयत्रापि षष्ठी विभक्ति वर्तते, सा च सौत्रत्वात् लुप्ता वर्तते। लुप्त षष्ठी के पदे इमे। तर्हि अस्य सूत्रस्य अयम् अर्थः कथं जातः? तत्र अनुवृत्तिः चिन्तनीया। उपसर्गाद समासेपि अणोपदेशस्य इति सूत्रात् उपसर्गात् इति पंचम्येकवचनान्तं पदम् अनुवृत्तम्। किंच रसाभ्यां नोणः समानपदे इति सूत्रात् समानपदे इति पदं विहाय अन्यत् सर्वम् अनुवर्तनीयम्। रसाभ्यां नः णः एवं च अर्थो जायते उपसर्गस्थात् निमित्तात्। उपसर्गात् इति पदम् अनुवृत्तम्, तस्य अन्वयः कर्तव्यः रसाभ्याम् इत्यनेन सह। रेफषकारौ णत्वस्य निमित्ते स्तः। उपसर्गस्य रेफषकाराभ्यां सह अन्वयः कथं स्यात्?
रेफषकारौ उपसर्गौ न स्तः, उपसर्गौ रेफषकार रूपौ न स्तः, अतः उपसर्ग पदस्य उपसर्गस्थे अर्थे लक्षणा विधेया। रेफषकारौ च णत्वस्य निमित्ते स्तः, अतः अर्थो भविष्यति उपसर्गस्थं यन्निमित्तं रेफषकार रूपम्। ज्ञायते? उपसर्गस्थं यत् रेफषकार रूपं निमित्तं णत्वस्य तस्मात्, तस्मात् अर्थात उपसर्गस्थात् रेफषकार रूपात् निमित्तात्। पंचमी श्रवणेन तस्माद्युत्तरस्य इति परिभाषया परस्य इत्यस्य लाभो भविष्यति अव्यवहितस्य परस्य। अतः अर्थः क्रियते उपसर्गस्थात् निमित्तात् परस्य। परस्य कस्य? लोट आनि। उभेपि पदे षष्ठ्यन्ते स्तः, अतः लोट अर्थात लोटः, लोटः अर्थात लोटः स्थाने आदिष्टस्य लोडादेशस्य। लोट लकारस्य स्थाने आदेश रूपः यः कः? आनि। आनि इति शब्दः। उत्तम पुरुषैक वचने लोटः स्थाने मिहि आदेशः तस्य मेर्निः इति, निहि आदेशः तस्य आडागमः आडुत्तमस्य पिच्च इति, तदा रूपं जायते आनि। आनि इति रूपं लोडादेशु रूपं वर्तते। तस्य आनि इत्यस्य अवयवः यः नकारः, तस्य नकारस्य अणत्वं भवति। नोण अनुवृत्तम् अस्ति, रसाभ्यां नोणः इति अनुवृत्तम् अस्ति, अतः अर्थो जायते नकारस्य स्थाने णकारः आदेशो भवति। सूत्रस्य अर्थः बुद्धः उपसर्गस्थं यत् णत्वस्य निमित्तं रेफरूपं वा षकार रूपं वा, तस्मात् परः यः लोडादेश रूपः आनि इति शब्दः, तस्य शब्दस्य अवयवः यः नकारः, तस्य नकारस्य स्थाने णत्वं णकारादेशो भवति। णत्व प्रकरणे सर्वत्र अट् कुपवाङ् नुम् व्यवायेपि इति सूत्रं वर्तते इति न विस्मरणीयम्। निमित्तस्य स्थानिनश्च मध्ये अट कवर्ग पवर्ग आंग नुम एषां व्यवधाने सत्यपि एतदतिरिक्तस्य कस्यचित् वर्णस्य अव्यवधाने सति रसाभ्यां परस्य नस्य णो भवति। मध्ये यदि व्यवधानम् अस्ति तर्हि अडादीनाम् एव व्यवधानम्। अट्कुवाङ् व्यवायेपि इति सूत्र व्याख्यायां विस्तरसः स्पष्टीकृतम्। अडादीनां व्यवाये सत्यपि णत्वं भवति, किन्तु अडादीनामेव व्यवाये न तु अडादि भिन्न व्यवाये। सः नियमः सर्वत्र णत्व प्रकरणे प्रवर्तते। अतः अत्रापि वक्ष्यमाणे उदाहरणे तद् ध्येयम्। उदाहरणं किमस्ति अस्य सूत्रस्य? उदाहरणम् अस्ति प्रभवाणि। प्रभवाणि इति उदाहरणम्। भू धातोः लोटि लकारे उत्तम पुरुषैक वचने रूपं साधितं भवानि। भवानि भवाव भवाम उत्तम पुरुषेत्रेषु वचनेषु रूपाणि सन्ति। उत्तम पुरुषैक वचने रूपम् अस्ति भवानि। तत्र प्र इत्यस्य उपसर्गस्य ते प्राग् धातोः इति व्यवस्थया
तिङन्तात् धातोः पूर्वम् अव्यवहिततया प्रयोगः कृतः। प्र इत्युपसर्गस्य योगे रूपं जातं प्रभवानि। अत्र तु रसाभ्यां नोणः समानपदे इति सूत्रं न प्रवर्तते। कुतः? यतो हि तत् सूत्रं समानपदे अखंड पदे एव प्रवर्तते। एकस्मिन् पदे प्रवर्तते अखंड रूपे। अत्र तु पदद्वयं वर्तते। प्र इति सुबन्तम् एकं पदम्, भवानी इति तिङन्तम् एकं पदम्। णत्वस्य निमित्तं रेफः सः वर्तते पूर्वस्मिन् प्र इति पदे। स्थानी नकारः सः वर्तते भवानी इति अन्यस्मिन् पदे। अतः एक पदस्थत्वाभावात् रसाभ्यां नोणः समान पदे इति सूत्रेण णत्वं न सिद्ध्यति। तदर्थं सूत्रमिदं कृतम् आनिलोट। घटयतु उदाहरणे सूत्रमिदम्। उपसर्गस्थं यन्निमित्तम् उपसर्गः प्र इति तत्स्थं रेफस्य निमित्तं वर्तते, णत्वस्य निमित्तं वर्तते रेफः। तस्मात् रेफात् परः अडादिभिर्व्यवहितः। यह लोडादेशस्य आनि इत्यस्य नकारः। भवानी इत्यत्र आनि इति शब्दः वर्तते, तदवयवः नकारः वर्तते। स च नकारः रेफात् परः अस्ति। तयोर्मध्ये केषां व्यवधानं वर्तते? रेफात् परः प्र इत्यत्र अकारः वर्तते, सः अस्ति अट्। तस्मात् परः भकारः, स अस्ति पवर्गः। तस्मात् परः अकारः, सोऽपि वर्तते अट्। तस्मात् परः वकारः, सोऽपि वर्तते अट्। तस्मात् परः आकारः, सोऽपि वर्तते अट्। तदनन्तरम् अस्ति नकारः। तो मध्ये ये वर्णाः सन्ति ते अडाद्यन्तर्गताः एव सन्ति। अतः सन्ति पवर्गः अस्ति, एकः भकारः। अडाद्यतिरिक्तः कश्चन वर्णो मध्ये नास्ति। अतः अडादिभिरेव व्यवाये इति नियमात् अत्र ये मध्ये वर्णाः सन्ति तेषां सर्वेषां व्यवधानेपि उपसर्गस्थात् निमित्तात् परस्य रेफात् परस्य नकारस्य णत्वं जायते, सिद्ध्यति अनेन सूत्रेण आनिलोट इत्यनेन। नकारस्य णत्वे कृते रूपं भवति प्रभवाणि। यथा प्रभवाणि इति णत्वं कृतं तथैव इदं णत्वं दुर्भवानि इत्यत्रापि प्राप्तम् अस्ति। अत्रापि उपसर्गः वर्तते दुर् इति। निस्निर् दुष् दुर् उपसर्गाः सन्ति प्रादिगणपठिताः। उपसर्गः अस्ति दुर्, तत् स्थम् णत्वस्य निमित्तं वर्तते रेफः। तस्मात् रेफात् परः भवानी इत्यत्र लोडादेशः आनि शब्दः वर्तते। तदवयवस्य नकारस्य णत्वं प्राप्तम् अस्ति, किन्तु अत्र णत्वं नेष्यते। दुर्भवानी अत्र नकारस्य णत्वं नेष्यते। आनिलोट इति सूत्रं घटते, अतः णत्वं प्राप्तम् अस्ति। तन्निवृत्त्यर्थं भगवता वार्तिककृता वार्तिकं विरचितं वार्तिकम् अस्ति दुरः षत्वणत्वयो रूपसर्गत्व प्रतिषेधो वक्तव्यः। दुर् इति प्रादिगणे पठितः उपसर्गः अस्ति,
किंतु यदि तम उपसर्गम निमित्तीकृत्य कुत्रचित् प्रयोगे षत्वं प्राप्तं भवेत् णत्वं वा प्राप्तं भवेत् तदा तयोः षत्वणत्वयोः कार्ययोः कर्तव्ययोः दुरः उपसर्गत्वं न भवति किंतु निषिध्यते। किम निषिध्यते? दुरः उपसर्गत्वं। दुर उपसर्गो न भवति। अस्ति दुर उपसर्ग क्रियायोगे दुरः उपसर्ग संज्ञा अस्ति किंतु षत्वे कर्तव्ये णत्वे च कर्तव्ये तस्य उपसर्ग संज्ञा निषिध्यते अनेन वार्तिकेन। उपसर्गत्व प्रतिषेधो वक्तव्यः इति कथनेन दुरः उपसर्गत्वं निवार्यते। यदा दुर उपसर्ग एव न भवति तदा णत्वं कथं स्यात्? अतएव दुर्भवानि इत्यत्र आनिलोट इति सूत्रेण णत्वं न भवति। प्राप्तमस्ति किंतु दुरः षत्वणत्वयोरुपसर्गत्व प्रतिषेधो वक्तव्यः इति वार्तिकेन णत्वे कार्ये विधातव्ये दुरः उपसर्ग संज्ञायाः निषेधे कृते सति उपसर्गत्वाभावात् सूत्रार्थस्य अघटनात् णत्वं न भवति। यदा दुरः उपसर्गत्व निषेधो विहितः तदा सूत्रार्थो अत्र न घटिष्यते। कुतः? उपसर्गस्थत्वाभावात्। दुर इत्यत्र यः रेफः सरेफः उपसर्गस्थो नास्ति। सूत्रस्य अर्थः वर्तते उपसर्गस्थात् निमित्तात् परस्य। णत्वस्य निमित्तं तु वर्तते रेफः दुर्भवानि इत्यत्र किंतु सरेफः उपसर्गस्थो नास्ति। यतो हि वार्तिकेन तस्य उपसर्गत्व निषेधः कृतः। अतएव दुर्भवानि इत्यत्र णत्वं न भवति। अवगतम्? एवमेव षत्वे कर्तव्येपि णत्वस्य निषेधो उपसर्गत्वस्य निषेधो विधीयते वार्तिकेन। तस्यापि उदाहरणं प्रसंगतः दातव्यं। तत् उदाहरणं दत्तमस्ति दुः स्थितिः। दुर् स्थितिः इत्यत्र यदि दुर् इति उपसर्ग संज्ञकः यथा अन्यत्र भवति तथैव अत्रापि स्यात् तदा किं भवेत्? दुर् इति उपसर्गात् परस्य स्थितिः इत्यत्र यः स्था धातुः तदवयवः यः सकारः दन्त्यः तस्य सकारस्य मूर्धन्यादेशः स्यात्। उपसर्गात् सुनोति सुवति स्यति स्तौति स्तोभति स्था सेनय सेध सिच संजस्वन्याम् इति सूत्रेण उपसर्गस्थात् निमित्तात् परस्य षत्वस्य निमित्तं वर्तते इण् कवर्गश्च इणकोः इत्यधिकारात्। तो उपसर्गस्थं यन्निमित्तं षत्वरूपं कवर्गरूपं वा तस्मात् परे ये धातवः परिगणिताः सन्ति सुनोति इत्यादयः तेषु परिगणितेषु स्था धातुरपि वर्तते। स्था धातोः सकारस्य दन्त्यस्य मूर्धन्यादेशो भवति। षकारः आदेशो भवति। सः अत्र प्राप्तः दुर् इति उपसर्गः। तत्स्थं निमित्तं रेफः इण् तस्मात् परः यः स्था धातुः तस्य यः सकारः तस्य प्राप्तं यत् षत्वं तद् वार्यते। कथं? दुरः षत्वणत्वयोरुपसर्गत्व प्रतिषेधो वक्तव्यः इति वार्तिकेन षत्वे कार्ये कर्तव्ये दुरः उपसर्ग संज्ञायाः निषेधात्।
यदा दुरः उपसर्ग संगेव न भविष्यति तदा दुर इत्यत्र यः रेफः इण सः उपसर्गस्थो न भविष्यति। अतएव तस्मात् परस्यापि स्थाधातोः सकारस्य मूर्धन्यादेशो न भवितुम् अर्हति। षत्वकार्ये कर्तव्ये दुरः उपसर्ग संज्ञायाः निषेधस्य उदाहरणं दुः स्थितिः अत्र षत्वाभावः। णत्वे कार्ये कर्तव्ये दुरः उपसर्ग संज्ञायाः निषेधस्य उदाहरणं दुर्भवानि इति अत्र णत्वाभावश्च सिद्ध्यति। एवमेव अंतर्भवानि अंतर्भवाणि अत्र भवानी इत्यत्र यः आनि शब्दः तदवयवस्य नकारस्य णत्वं भवति। तत् कथं भवति इति विचारणीयम्। यतोहि अत्र णत्वस्य निमित्तं यः रेफः सः अंतर इति शब्द मध्ये वर्तते, शब्दस्य अवयवः वर्तते, किन्तु अंतर शब्दस्तु उपसर्ग संज्ञको नास्ति। उपसर्गः क्रियायोगे इत्यनेन क्रियायोगे क्रियावाचक धातु योगे प्रादीनां भवति उपसर्ग संज्ञा। अंतर शब्दस्तु प्राद्यंतर्गतो नास्ति, अतः तस्य उपसर्ग संज्ञा नास्ति। अतः अंतर इत्यत्र यः रेफः सः उपसर्गस्थो न भवति। रेफस्य उपसर्गस्थत्वाभावात् भवानी इत्यत्र नकारस्य णत्वं कथम् इति प्रश्नः उदेति। तं प्रश्नं समाधातुं पुनः वार्तिकं कृतम्। तत् किम्? वार्तिकम् अस्ति अन्तः शब्दस्यां विधि अन्तः शब्दस्यां की विधि णत्वेषु उपसर्गत्वं वाच्यम्। अन्तः शब्दस्य अंग विधौ की विधौ णत्व विधौ च एतेषु त्रिषु विधिषु अंग विधि की विधि णत्व विधिषु अंतर इत्यस्य शब्दस्य उपसर्ग संज्ञा विधेया। उपसर्ग संज्ञा ज्ञातव्या। अंतर शब्दः उपसर्ग संज्ञको नास्ति इति सत्यं, किन्तु अनुपसर्गस्यापि तस्य अंतर इति शब्दस्य उपसर्ग संज्ञा ज्ञातव्या त्रिषु विधिषु कर्तव्येषु। केषु केषु? अंग विधौ, णत्व विधौ, की विधौ च। अंग प्रत्ययः अस्ति, की प्रत्ययः अस्ति, णत्वम् आदेशः अस्ति। एतेषु विधिषु विधेयेषु अंतर शब्दस्य उपसर्ग संज्ञा वक्तव्या। अंतर शब्दम् उपसर्गं मत्वा यदि अंग प्रत्ययः कर्तुम् इष्यते तर्हि स विधातव्यः। अंतर शब्दम् उपसर्गं मत्वा यदि कुत्रचित् किहि प्रत्ययः विधातव्यः तर्हि विधीयताम्। एवं यदि णत्वं कुत्रचित् इष्टम् अस्ति तर्हि अंतर शब्दम् उपसर्गं मत्वा णत्वं विधातुं शक्यते। त्रयाणाम् अपि विधीनाम् उदाहरणं क्रमशः दत्तमस्ति। अंग विधानस्य उदाहरणम् अंतर्धा, की विधानस्य उदाहरणम् अंतर्धिः, णत्वस्य अंतर्भवाणि। अंतर्धा इत्यत्र अंतर शब्द पूर्वकः यः धा धातुः वर्तते तस्मात् धा धातोः आतश्चोपसर्गे इति सूत्रेण अंग प्रत्ययः विहितः अस्ति। सः भवति उपसर्गे उपपदे सति। अत्र उपपदं वर्तते
अंतर इति तत्तु उपसर्ग संज्ञकम नास्ति तर्हि कथम आकारांतादपि धा धातोः अंग प्रत्ययः भविष्यति इति प्रश्नः अस्ति। स प्रश्नः अनेन वार्तिकेन समाधीयते। अंग विधौ अंग प्रत्यये विधातव्ये अंतर इत्यस्य शब्दस्य उपसर्ग संज्ञा ज्ञेया। अनेन वार्तिकेन अंतर शब्दस्य उपसर्ग संज्ञायां कृतायां तस्मिन् उपपदे सति आकारान्तात् धा धातोः अंगि प्रत्यये धातोः आकारस्य आतो लोप इति च इति लोपे अंतर्ध इति रूपम् स्त्रियाम् अधिकारे विहितोऽयं अंग प्रत्ययः अस्ति। अतः स्त्रीत्व विवक्षायां टापि च वर्ण दीर्घे अंतर्धा इति रूपं सिद्ध्यति। एवमेव ई प्रत्ययस्य उदाहरणम् अंतर्धिः। अत्र अंतर इति पदं धा इति धातुः तस्मात् धातोः उपसर्गे घोः किः इति सूत्रेण घुसंज्ञकः यः धा धातुः तस्मात् उपसर्गे उपपदे सति किः प्रत्ययो भवति। अनेन वार्तिकेन अंतर शब्दस्य उपसर्ग संज्ञायां कृतायां घुसंज्ञकः यः धा धातुः तस्मात् परः किः प्रत्ययो जायते। उपसर्गे घोः किः इति सूत्रेण तत्र ककारस्य संज्ञायां लोपे इकारः अवशिष्यते। तस्मिन् परे धातोः आकारस्य आतो लोप इति च इति लोपो भवति। धातुः धकारः अवशिष्यते प्रत्यये इकारः तयोः सम्मेलने धि इति भवति। अंतर इति उपपदम् अंतर्धि इति जातं समासः उपपद समासः अस्ति। अंतर्धि शब्दात् प्रथमैकवचने अंतर्धिः इति रूपम्। अंतर्धा इति प्रथमैकवचने अस्ति तत्र सोः सकारस्य लोपो भवति कल्ज्ञाभ्यो दीर्घात् इति। अत्र तु इक्खि प्रत्ययान्तः शब्दः पुल्लिङ्गः वर्तते तस्य सकारस्य ऋत्वे विसर्गे अंतर्धिः इति रूपं भवति। णत्वस्य उदाहरणम् अंतर्भवाणि। अत्रापि वार्तिकेन अनेन अंतर शब्दस्य उपसर्ग संज्ञायाम् उपसर्गस्थं निमित्तं रेफः तस्मात् परः अडादि व्यवहितः यः आनि इत्यस्य नकारः तस्य नकारस्य णत्वं भवति। णत्वे कृते अंतर्भवाणि इति रूपम्। यथा प्रभवाणि इत्यत्र णत्वं तथैव अंतर्भवाणि इत्यत्रापि णत्वं भवति किन्तु दुर्भवानि इत्यत्र न भवति दुरः उपसर्गत्व प्रतिषेधात्। किम् अग्रे पाठः सारणीयः अस्ति समयः भवतु तर्हि अत्रैव पाठः विरम्यते। अग्रिमः पाठः श्वः भविष्यति। ओम शान्तिः शान्तिः शान्तिः।